नमो विष्णु कारणमुच्यते योगारूढस्य तस्य समाकारणमुच्यते बाहिनेन्द्रियार्थेषु न कर्मसु सज्जते सर्वसंकल्पसंन्यासी योगारूढस्तदुच्यते उद्धरेदात्मनात्मानमात्मानमवसादयेत् आत्मैव ह्यात्मनो बन्धु आत्मैव रिपुरात्मनः बन्धुरात्मात्मनस्तस्य येनात्मैवात्मना जितः अनात्मनस्तु शत्रुते वर्तेतात्मैव शत्रुवत् जितात्मनः प्रशान्तस्य परमात्मा समाहितः नमो नमः नमो विवस्वते ब्राह्मणो भास्वते विष्णुर् तेजसे जगत् सवित्रे शुचया सवित्रे शुचया कर्म दायिनी ईधाम आर्धा अवगते श्री शुच्याय नमः आदुष्यपि च पापेषु बुद्धिर्विशिष्यते योगीं सतत आत्मानं रहसि स्थितः एकाकी चित्तात्मा निराशीर परिग्रहः चौदेशे प्रतिष्ठाप्य धीरवासनमात्मनः नमो जवाकुसुमं शोकाश कैशवीरं महादूते अंतवरि सर्वो पावक्तो तनो तस्मिन् दिवाकरो भगवते